नमस्ते। अद्यतनपञ्चाङ्गम्। विश्वावसु संवत्सरः, दक्षिणायनं, शरत् ऋतुः, आश्विनमासः, कृष्णपक्षः, तृतीया तिथिः, भरणिनक्षत्रं, गुरुवासरः। सूक्तिः। आनो भद्राः क्रतवो यन्तु विश्वतः। May noble thoughts come to us from all directions. अद्यतन कथा। दाता तु भगवान् एव। हजरत इब्राहिमः नाम कश्चन राजा आसीत् पूर्वम्। कदाचित् तेन कश्चन सेवकः नियुक्तः। सः सेवकः राज्ञः सेवार्थं सज्जः सन् राजानं प्रणम्य विनयेन अतिष्ठत्। भवतः नाम किम्? प्रीत्या अपृच्छत् राजा। यत् नाम भवते रोचते तेन नाम्ना निर्दिश्यतां प्रभो इति अवदत् सेवकः। कीदृशं कार्यं कर्तुम् इच्छति भवान्? राजा पुनः अपृच्छत्। भवान् यत् आदिशति तत् अहं करिष्यामि, सेवकः अवदत्। कीदृशः वेषः रोचते भवते? राजा पुनः अपृच्छत्। तदा सेवकः अवदत्, प्रभो, यं वेषं भवान् मह्यं यच्छेत् तदेव रोचते मह्यम्। कीदृशम् आहारम् इच्छति भवान्? राजा पुनरपि अपृच्छत्। तत्र भवान् यादृशेन आहारेण अनुगृह्णीयात् तादृशः आहारः इति पुनरपि विनयेन अवदत् सेवकः। एतत् श्रुत्वा राजा सिंहासनात् अवतीर्य तस्य सेवकस्य स्कन्धयोः हस्तं संस्थाप्य अवदत्, भ्रातः, भवान् अस्ति मम गुरुतुल्यः। भगवता यत् दत्तं तदेव एष्टव्यम् इति नीतिः भवता अद्य बोधिता। तत् कुरुष्व मदर्पणम् इति वचनं स्मारितं भवता। अप्रार्थितः अपि भगवान् सर्वं ददाति एव। तेन यत् दत्तं तत् प्रसादरूपेण स्वीकरणीयम् अस्माभिः इति। ततः तं सेवकं स्वस्य वैयक्तिकसेवकत्वेन नियुक्तवान्। कथा अवगता वा? प्रश्नाः। भवतः नाम किम् इत्यस्य प्रश्नस्य उत्तरं किं ददाति सेवकः? भवतः नाम किम् इत्यस्य प्रश्नस्य उत्तरं किं ददाति सेवकः? कीदृशं कार्यम् इच्छति भवान् इत्यस्य प्रश्नस्य उत्तरं किं ददाति सेवकः? कीदृशं कार्यम् इच्छति भवान् इत्यस्य प्रश्नस्य उत्तरं किं ददाति सेवकः? कीदृशम् आहारम् इच्छति भवान्? कीदृशम् आहारम् इच्छति भवान् इत्यस्य प्रश्नस्य उत्तरं किं ददाति सेवकः? राजा किमर्थं सिंहासनात् अवतीर्य सेवकस्य उक्तवान्? राजा किमर्थं सिंहासनात् अवतीर्य सेवकस्य उक्तवान्? अनन्तरं राजा के वदति? अन्ते राजा सेवकं किं करोति? धन्यवादः।